नपा चतुर्थस्कन्धः अथ षष्ठोऽध्यायः 6th chapter from श्लोका 1 मैत्रेय उवाच अथ देवगणा सर्वे रुद्रानीकैः पराजिताः शूलपट्टिशनिस्त्रंशत् शूलपट्टिशनिस्त्रिंश गदा परिघमुत्करैः छिन्न भिन्न सर्वांगाः कर्तृक् सभ्या भयाकुलाः स्वयंभुवे नमस्कृत्य सास्येनैतन्यवेदयन् न्यवेदयन् उपलभ्य पुरैवैतत् भगवान् अब्जसम्भवः नारायणश्च विश्वात्मा तस्याध्वरवीयतुः तदा कर्ण्य विभुः प्राह जीयसि कृतागसि हेमाय तत्र सा भूयात् तत्र सा भूयात् इत् न प्रायेण बुभूषत अथापि योऽयं कृतकिल्बिषा भवम् शोभागभाजं परादुः
आशासाना जीवितमध्वरस्य लोकस्य पालकुपितेन यस्मिन् तमाशु देवं प्रियया विहीनम् क्षमापयध्वं हृदि विद्धं दुरुक्तैः नाहं न यज्ञो न च यूयमन्ये ये देहभाजो मुनयश्च तत्त्वम् विदुः प्रमाणं बलवीर्ययोर्वा यस्यात्मतन्त्रस्य क उपायं विधित्सेत् तमादिश्य सुरानजस्तैः समन्वितः पितृभिः सप्रजेशैः ययो स्वदिष्ण्यानि लयं पुरद्विषः कैलासमद्रिप्रवरं प्रियं प्रभो जन्मौषधि तपो मंत्र योग सिद्धैर्नरेतरैः इष्टं किन्नर गन्धर्वैः अप्सरोभिर्वृतं सदा ज्ञानामणिमये शृङ्गैः नानाधातु विचित्रितैः
नानाद्रुमलता गुल्मैः नानामृगगणावृतैः नानामलप्रश्रवणैः नानाकन्दरसानुभिः रमणं विहरन्तीनाम् रमणैः सिद्धयोषिता मयूरकेकाभिरुतम् मदान्धालिविमूर्च्छितम् प्लावितैरक्तकण्ठानाम् पूजितैश्च पतत्रिणा आह्वयन्तमिवोढस्तैः द्विजान् कामदुभैर्द्रुमैः व्रजन्तमिव मातङ्गैः गृह्णन्तमिव निर्झरैः मन्दारे पारिजातैश्च सरलैश्च उपशोभितम् समालैशालतालैश्च कदम्बैर्दीपैश्च नागपुन्नागचम्पकैः पाटल अशोकबकुलैः कुन्दैः कुरबकैरपि
जातिभिः वृक्षकैर्मल्लिकाभिश्च माधवीभिश्च मण्डितम् पनस उद्दुम्बराश्वत्थ लक्ष न्यग्रोदहिङ्गुभिः ऊर्ध्वैः ओषधिभिः पूगैः राजपूगैश्च जम्बुभिः कर्जूराम्राटकाम्राजीः मधुकेन्दुदैः द्रुमजातिभिरन्यैश्च राजितं कुमुद उत्पलकल्हार शतपत्रवनर्धिभिः नलिनीषु कलं पूजते खगवृन्दोपशोभितम् कुमुद उत्पलकल्हार मृगैशाखा मृगैक्रोडैः मृगेन्द्रैरिक्षशल्यकैः रवये शरभैर्व्याघ्रैः दुरुभिर्महिषादिभिः कर्णान्त्रैकपदाश्वास्यैः निर्जुष्टं मृगनाभिभिः कदलीखण्डसमृद्ध नलिनी
పులిన శ్రియం పర్యస్తం నందయా సత్యాః తాన పుణ్యతరోదయా విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః తదృశస్తత్ర తే రమ్యా అలకాం నామ వైపురీ వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం నందా చ అలకనందా చ సరితౌ బాహ్యతః పురః తీర్థపాదపదాంభోజ రజసాతీవ పావని యయోసురస్త్రియక్షత్తః అవరుహ్య స్వదిష్ట్యతః క్రీడంతి పుంసః సించంత్యః విగాహ్యరతి కర్షితాః విగాహ్యరతి కర్షితాః